स्वाहा, कनकाय स्वाहा, रत्नाय स्वाहा, कृष्णाय स्वाहा, सुप्रभाय स्वाहा, ललिताय स्वाहा, भूरूपाय स्वाहा, गोरुभ्यः स्वाहा। ओम हिरण्य कनकाभ्यां स्वाहा, कनका रत्नाभ्यां स्वाहा, रत्ना कृष्णाभ्यां स्वाहा, कृष्णा सुप्रभाभ्यां स्वाहा, सुप्रभा जक्ताभ्यां स्वाहा, जक्ता भूरूपाभ्यां स्वाहा, जक्ता भूरूपाभ्यां हिरण्य कनका रत्ना कृष्णा सुप्रभा जक्ता भूरूपेभ्यः स्वाहा। कुशोरि अनन्तदानवर मध्ये बालाग्नि यवनाग्नि वृद्धाग्नि शिवाग्नि मध्ये ओम अनन्तासनाम सिंहासनाम योगासनाम पद्मासनाम विमलासनाम विमलासभ्यं गणपत्यासनाम गणपति मूर्तये नमः। ओम न्यासादिगुणिदाय ओम ईशानुद्धाय नमः। ओम हेतुपुरत्राय गणपतये नमः। अघोरजय गणपतये नमः। वामदेवत्याय गणपतये नमः। उज्ज्वलदातमो गणपतये नमः। ओम शांतिकलाय गणपतये नमः। विद्याकलाय ओम शांतितीर्थकलाय नमः। शांतिकलाय नमः। विद्याकलाय नमः। प्रेताकलाय नमः। निमित्तकलाय नमः। ओम ग्राम ग्रं गणपतये नमः। मूलेन वाक्यं पुष्पयञ्जलिमा पूर्य कणस्थकदलीभूत परशुकमित्तकं बालसूर्यप्रभाकारं वन्दे बालगणाधिपम्। ओम ग्लांगं विद्यालयं ओम नेत्रेभ्यः एकदन्ताग्निः वक्रतुण्डाग्निः अन्नो दन्ति प्रचोदयात्। महागणपतये नमः। मूलेन वाक्यं ग्रां गणपतये नमः। आवाहन स्थापन सन्निधान सर्वं दिग्बन्धमपकर्तारते धेनु रुद्रान्तग्रहे स्वागते महागणपति।